जय श्री कृष्ण. This video is for गीता ऑलिम्पियाड 2025. माझे नाव विनय कुलकर्णी. भगवद्गीता पठन. अध्याय 16. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः. श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागशान्तिरपैशुनं दयाभूतेष्वलोलुप्तं मार्दवं ह्रीरचापलं तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. दम्भो दर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञाने चाभिजातस्य पार्थसम्पदमासुरीं. दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च. दैवो विस्तरशः प्रोक्त असुरं पार्थ मे शृणु. प्रवृत्तिं च निवृत्तिं च जनान् विदुरासुराः. न शौचन्नापि चाचारो न सत्यं तेषु विद्यते. असत्यमप्रतिष्ठन्ते जगदाहुरणीश्वरम्. अपरस्परसम्भूतं किमन्यत् कामहेतुकम्. एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः जगतो हिताः. काममाश्रित्य दुष्पूरन् दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः. चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः. कामोपभोगपरमा एतावदिति निश्चिताः. आशापाशशतैर्बद्धाः कामक्रोधपरायणाः. ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्. इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्. इदमस्तीदमपि मे भविष्यति पुनर्धनम्. असौ मया हतः शत्रुर्हनिष्ये चापरानपि. ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी. आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया. यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः. अनेकचित्तविभ्रान्ता मोहजालसमावृताः. प्रसक्ता कामभोगेषु पतन्ति नरकेषु च. आत्मसम्भाविता स्तब्धा धनमानमदान्विताः. यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम्. अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः. मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः. तानहं द्विषतः क्रूरान् संसारेषु नराधमान्. क्षिपाम्यजस्रमशुभान् असुरीष्वेव योनिषु. असुरीं योनिमापन्ना मूढा जन्मनि जन्मनि. मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्. त्रिविधं नरकस्येदन् द्वारन्नाशनमात्मनः. कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्. एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः
अचरत्यात्मनः श्रेयस्ततो याति पराङ्गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिं तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। ॐ श्रीकृष्णार्पणमस्तु। जय श्री कृष्ण।